वागर्थाविव सम्पृक्तौ वागर्थ प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। प्रियाः काव्यकुतूहलिनः, वयं मेघदूतस्य अध्ययनं किञ्चित् कुर्वन्तः स्मः। पूर्वतने सत्रे एकादशः श्लोकः अस्माभिः पठितः आसीत्। तत्र यक्षः मेघं वदति, गमनमार्गे राजहंसाः भवतः सहायाः भवन्ति इति एकादशे श्लोके वर्णितम् आसीत्। ततः अग्रे इदानीमस्ति द्वादशः श्लोकः। एवमस्ति, आपृच्छस्व प्रियसखममुं तुङ्गमालिङ्ग्यशैलम् वन्द्यैः पुंसां रघुपतिपदैरङ्कितं मेखलासु काले काले भवति भवतो यस्य संयोगमेत्य स्नेहव्यक्तिश्चिरविरहजं मुञ्चतो बाष्पमुष्णम् इति श्लोकः अस्ति। पदविभागः, आपृच्छस्व प्रियसखम् अमुं तुङ्गम् आलिङ्ग्य शैलम् वन्द्यैः पुंसां रघुपतिपदैः अंकितं मेखलासु काले काले भवति भवतः यस्य संयोगम् एत्य स्नेहव्यक्तिः चिरविरहजं मुञ्चतः बाष्पम् उष्णम् इति पदविभागः। पूर्वतनसत्रे किञ्चित् वेगः आसीत् इति कश्चन अभिप्रायः आगतः, अतः अद्य मन्दं मन्दमेव कथयामि। सावधानं पठन्तः गच्छामः। अस्मिन् श्लोके यक्षः मेघम् उद्दिश्य वदन् अस्ति, इतः भवता प्रस्थानं करणीयम्। कञ्चित् कालं भवान् अत्र आसीत्। अत्र यः पर्वतः अस्ति, रामगिरिः अस्ति, चित्रकूटपर्वतः अस्ति, एषः भवतः मित्रम् अहं जानामि। किन्तु इदानीं भवता मित्रं परित्यज्य प्रस्थानं करणीयम्। प्रस्थानसमये वयं किं कुर्मः इति चेत् आप्रच्छनं कुर्मः। आप्रच्छनम् इत्युक्ते मित्रं वा माता वा पिता वा यः अस्ति तम् आहूय तस्य समीपं गत्वा अहमिदानीं प्रस्थानं करोमि, अनुमतिं ददातु इति प्रार्थना करणमस्ति किल, एतदेव आप्रच्छनम्। भवतः मित्रम् अस्ति एषः पर्वतः। पर्वतः कीदृशः अस्ति इति चेत् तुङ्गः, उन्नतः पर्वतः अस्ति। एषः भवतः प्रियसखः अस्ति, उन्नतः अस्ति एषः पर्वतः। तादृशं तुङ्गं प्रियसखम् अमुं शैलम् आपृच्छस्व। एतस्य पर्वतस्य आप्रच्छनं करोतु। अहं गत्वा आगच्छामि इति उक्त्वा इतः प्रस्थानं करोतु। पुनः अस्य पर्वतस्य किञ्चित् वैशिष्ट्यमस्ति। किमिति चेत् इदं शैलमस्ति पुंसां वन्द्यैः रघुपतिपदैः मेखलासु अंकितम्। अस्मिन् पर्वते मेखला प्रदेशे
मेखला शब्दस्य कटकः इति वदन्ति। पर्वतस्य उपरितनः कश्चन भागः यत्र सञ्चरितुं शक्यते तादृशः भागः। तादृशेषु प्रदेशेषु भगवान् श्रीरामचन्द्रः वनवासकाले पद्भ्याम् अटितवान् अस्ति। तस्मात् कारणात् तासु मेखलासु नाम तेषु कटकप्रदेशेषु रघुपतेः श्रीरामचन्द्रस्य पदानि अंकितानि सन्ति, चिह्नितानि सन्ति। श्रीरामचन्द्रस्य पदचिह्नानि अधुनापि तत्र दृश्यन्ते। अतः तानि च पदचिह्नानि पुंसां वन्द्यानि, सर्वेषामपि मनुष्याणां वन्दनयोग्यानि, नमस्कारयोग्यानि। श्रीरामचन्द्रस्य पदानि इत्युक्ते सर्वैरपि नमस्कारः करणीयः एव। अतः मेखलासु पुंसां वन्द्यैः रघुपतिपदैः अंकितः अस्ति एषः पर्वतः, एतत् शैलम्। तादृशम् एतत् शैलम् आलिङ्ग्य अपृच्छस्व। वयं जानीमः, अस्माकम् अनुभवः अस्ति, अस्माकम् अत्यन्तम् आत्मीयं मित्रं बन्धुः वा कदाचित् अस्मान् परित्यज्य गच्छति चेत् गमनात् पूर्वम् एकवारं समीपम् आगत्य दृढम् आलिङ्ग्य अनन्तरम् अहं साधयामि इति उक्त्वा गच्छति। तथा करणीयं भवता इदानीम्। अतः यक्षः वदन्नस्ति, हे मेघा अमुं प्रियसखं। कं प्रियसखम् इति चेत् तुंगं शैलं। कीदृशं शैलम् इति चेत् रघुपतिपदैः पुंसां वन्द्यैः रघुपतिपदैः मेखलासु अंकितम् अमुं तुंगं शैलम् आलिङ्ग्य आपृच्छस्व। एकं वाक्यं समाप्तम्। अनन्तरं वदति, साधयामि इत्युक्त्वा राम राम इत्युक्त्वा प्रस्थातव्यम् इदानीं। तर्हि मित्रस्य वियोगः जातः खलु इति पृष्टं चेत् उत्तरं वदति, काले काले भवति भवतो यस्य संयोगमेत्य। इदानीं गमनं सत्यं, भवान् गच्छति, किन्तु पुनः काले काले नाम प्रतिकालं। किं कः कालः इति चेत् प्रावृट् कालः, वर्षाकालः। इदानीं भवान् गच्छति, इतः प्रस्थानं करोति, अग्रे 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 गत्वा अलकानगरपर्यन्तमपि गच्छति। ततः भवान् पुनः आगामि वर्षे अत्र आगमिष्यति। आगामि प्रावृट् काले पुनरपि अत्रैव आगमिष्यति। काले काले नाम प्रति प्रावृट् कालं भवतः मित्रस्य च संयोगः भवति। यदा मित्रस्य संयोगः भवति तदा संयोगम् एत्य, संयोगं प्राप्य चिरविरहजं बाष्पम् उष्णं मुञ्चति भवान्। दीर्घकालपर्यन्तं विरहः आसीत्, प्रायः वर्षपर्यन्तं विरहः आसीत्। चिरविरहात् जातम् उष्णं बाष्पं भवति भवतः नेत्रयोः। तादृशं विरहात् जातं बाष्पम् उष्णं मुञ्चन् भवान् किं करोति इति चेत् स्नेहव्यक्तिं करोति। भवतः स्नेहस्य अभिव्यक्तिं करोति, प्रकाशनं करोति। इदानीं परित्यज्य गन्तव्यं खलु इति दुःखं नानुभवतु। प्रायः आगामि प्रावृट् काले पुनरपि भवान् अत्र आगमिष्यति। तदा चिरविरहात् भवतः मनसि यद् दुःखमस्ति तस्मात् कारणात् नेत्राभ्याम् अश्रूणि आगतानि भवन्ति। तादृशैः अश्रुभिः भवान् भवतः स्नेह प्रकाशनं कर्तुं शक्नोति एव। अतः चिंता करणीया नास्ति। इदानीम् अमुम् आपृच्छस्व इति वदन् अस्ति। तर्हि अन्वयः
संबोधनं नास्ति श्लोके, यद्यपि अमुं पुंसां वन्द्यैः रघुपतिपदैः मेखलासु अंकितम् अमुं प्रियसखं तुंगं शैलम् आलिंग्य परिष्वज्य अपृच्छस्व अप्रच्छनं करोतु। काले काले यस्य संयोगम् एत्य यस्य संयोगं प्राप्य चिरविरहजं बाष्पम् उष्णं बाष्पं मुञ्चतः भवतः स्नेहव्यक्तिः भवति। स्नेहस्य अभिव्यक्तिः प्रकाशनं तु भविष्यति। अतः इदानीम् आपृच्छस्व इति उक्त्वा गमने तस्य मनः सज्जं करोति यक्षः। एषः 12 श्लोकः। अग्रिमः श्लोकः अस्ति 13 श्लोकः। मार्गं तावत् शृणु कथयतः त्वत्प्रयाणानुरूपम् संदेशं मे तदनु जलद श्रोष्यसि श्रोत्रपेयम् खिन्नः खिन्नः शिखरिषु पदं न्यस्य गन्तासि यत्र क्षीण क्षीणः परिलघुपयः स्रोतसां चोपभुज्य। मार्गं तावत् शृणु कथयतः त्वत्प्रयाणानुरूपम् संदेशं मे तदनु जलद श्रोष्यसि श्रोत्रपेयम् खिन्नः खिन्नः शिखरिषु पदं न्यस्य गन्तासि यत्र क्षीणः क्षीणः परिलघु पयः स्रोतसां च उपभुज्य इति पदविभागः। इदानीं यक्षः वदन् अस्ति मया विषयद्वयम् उच्यते। प्रथमः विषयः कः इति चेत् मार्गस्य विवरणं। केन मार्गेण गन्तव्यं? मार्गं सम्यक् यदि न वदामि अन्यत्र कुत्रापि भवान् गच्छेत्। अतः प्रथमम् अहं मार्गं वदामि। सः मार्गः भवतः प्रयाणानुरूपः अस्ति। भवतः प्रयाणस्य निमित्तम् अत्यन्तम् अनुकूलः योग्यः मार्गः अस्ति। अतः मार्गं प्रथमं कथयिष्यामि, शृणोतु। तदनन्तरं संदेशं वदिष्यामि। संदेशं मे तदनु श्रोष्यसि। तो संदेशम् अहम् आरम्भे न वदामि, प्रथमं मार्गं वदामि। किमर्थम् इति चेत् आरम्भे संदेशं सर्वं वदामि, तदनन्तरं मार्गस्य विवरणं करोमि। तत्र गन्तव्यम्, अत्र गन्तव्यम्, एवं द्रष्टव्यम् इत्यादिकं वर्णनं यदा करोमि तद् श्रुत्वा सन्देशे विस्मृतश्चेत् तो सन्देशस्य महत्त्वं यदस्ति तद् कदाचित् न्यूनं भवति चेत्, अतः सः बुद्ध्या वदन् अस्ति प्रथमं मार्गं वदामि, मार्गं प्रथमं शृणोतु, तदनन्तरं मम सन्देशं। कीदृशः सन्देशः सः इति चेत् श्रोत्रपेयः अस्ति सन्देशः। श्रवणरमणीयः अस्ति, श्रोत्राभ्यां पातुं योग्यः सन्देशः श्रोत्रपेयः सन्देशः। भवतः अपि श्रोत्रपेयः, मम प्रियायाः अपि श्रोत्रपेयः। श्रोत्रपेयं सन्देशम् अनन्तरं भवान् श्रोष्यति, त्वं श्रोष्यसि अनन्तरं। स वदन् अस्ति मार्गं तावत् शृणु कथयतः। कथयतः मम सकाशात् मार्गं शृणु। कीदृशं मार्गम् इति चेत् त्वत्प्रयाणानुरूपं। तव प्रयाणस्य अनुरूपः यः मार्गः अस्ति तादृशं मार्गं प्रथमं तावत् शृणु।
तदनु तदनन्तरं हे जलद जलद इति संबोधन हे जलद तदनु तदनन्तरं श्रोत्रपेयं मास् मे संदेशं श्रोष्यसि मम संदेशः यः अत्यन्तं कर्णरमणीयः अस्ति श्रवणरमणीयः अस्ति श्रोत्रपेयं मम संदेशं त्वं श्रोष्यसि अनन्तरम् तर्हि इतः गमनसमये मार्गं विस्तरेण अनन्तरं तु वदिष्यामि तु भवता शिखरिषु पदं न्यस्य गन्तव्यम् मार्गे बहवः शिखरिणः लभ्यन्ते पर्वताः लभ्यन्ते तेषु शिखरिषु सर्वत्र पदं न्यस्य गन्तव्यम् पदं न्यस्य पादं संस्थाप्य अग्रे भवता गन्तव्यम् एवं प्रत्येकं पर्वते पदं न्यस्य यदा भवान् गच्छति निश्चयेन भवान् तदा खिन्नः भविष्यति खिन्नः नाम क्षीणबलः भवतः शरीरे इदानीं महत् बलं स्यात् किन्तु सर्वत्रापि पर्वतम् आरुह्य सर्वत्र पदं न्यस्य यदा गन्तव्यं तदा भवान् खिन्नः भवति तादृशः खिन्नः भवान् शिखरिषु पर्वतेषु पदं न्यस्य गमिष्यसि गन्तासि गमिष्यसि तथैव मार्गे गमनसमये भवतः तृषा भवेदेव पानीयं पातुम् इच्छा भवेदेव तदपि पातुं शक्नोति भवान् क्षीणः शरीरेणापि तदा भवान् क्षीणः भवति क्षीणः भवान् स्रोतसां पयः च उपभुज्य गन्तासि मध्ये मध्ये स्रोतांसि लभ्यन्ते जलस्थानयः लभ्यन्ते तत्र सर्वत्र गत्वा भवान् पयः उपभुज्य जलं सेवित्वा अग्रे गन्तुमर्हति तच्च पयः कीदृशं भवति इति चेत् परिलघुपयः इत्यस्य अर्थः अस्ति गुरुत्वदोषरहितः केषुचित् जलेषु गुरुत्वरूपः कश्चन दोषः भवति किन्तु एतेषु सर्वेषु स्रोतस्सु एतासु नदीषु इदानीं किं भवति इति चेत् गुरुत्वरूपः दोषः न भवति तादृशं जलं भवति तत्र परिलघुपयः भवति अतः एतासाम् अथवा एतेषां स्रोतसां परिलघुपयः उपभुज्य पीत्वा गन्तासि इति पूर्वतन पंक्तौ यत् क्रियापदमस्ति तेन सह अन्वयः इत्युक्ते भवान् एवं गमिष्यति तर्हि तात्पर्यं श्लोकस्य पुनः एकवारं वदामि हे जलद त्वत्प्रयाणानुरूपं मार्गं कथयतः मत्सकाशात् मार्गं शृणु तदनन्तरं मे श्रोत्रपेयं संदेशं श्रोष्यसि तदनु मे श्रोत्रपेयं संदेशं श्रोष्यसि अनन्तरं शिखरिषु पदं न्यस्य खिन्नः तथैव यत्र क्षीणः स्रोतसां परिलघुपयः च उपभुज्य त्वं गन्ता असि एवं भवान् गमिष्यति नाम त्वया गन्तव्यम् इति तात्पर्यम् एवं 13 श्लोकः अस्ति ततः अग्रिमः श्लोकः 14 श्लोकः एवं भवान् यदा गच्छन् भवति मम प्रार्थनाम् अङ्गीकृत्य शीघ्रम् इदानीं प्रस्थितः अस्ति इत्येव चिन्तयतु वेगेन गच्छन्नस्ति भवान् तदा अद्य भवन्तं कथं पश्यन्ति इति चेत्
अद्रे शृंगं हरति पवनः किं स्विदित्युन्मुखीभिः दृष्टोत्साहश्चकितचकितं मुग्धसिद्धाङ्गनाभिः स्थानादस्मात् सरसनिचुलात् उत्पदोदन्मुखखं दिङ्नागानां पथि परिहरन् स्थूलहस्तावलेपान् अद्रेः शृंगं हरति पवनः किं स्वित् इति उन्मुखीभिः दृष्टोत्साहः चकितचकितं मुग्धसिद्धाङ्गनाभिः स्थानात् अस्मात् सरसनिचुलात् उत्पत उन्मुखः खं दिङ्नागानां पथि परिहरन् स्थूलहस्तावलेपान् इति पदविभागः। अग्रिमस्य मार्गस्य विवरणं तु अनन्तरम्। इदानीं तु इतः प्रस्थानं करणीयं किल। कुतः प्रस्थानं, कथं, कथमपि भवान् गच्छन् अस्ति इति चिन्तयतु। तदा पर्वतस्य शिखरं यथा अस्ति तथा एव मेघस्य रूपम् इदानीं दृश्यते। तेन रूपेण भवान् यदा गच्छन् भवति तदा सिद्धाङ्गनाः भवन्तं पश्यन्ति। सिद्धानां, सिद्धाः साध्याः यक्षाः किन्नराः किंपुरुषाः इत्यादयः देवयोनयः सन्ति किल। सिद्धानाम् अङ्गनाः याः सन्ति ताः भवन्तं पश्यन्ति। भवतः दर्शनेन तासाम् आश्चर्यं भवति। ताः किं चिन्तयन्ति इति चेत् पवनः अद्रेः शृङ्गं हरति किं स्वित्। पवनः नाम वायुः कस्यचित् अद्रेः पर्वतस्य एव शृङ्गं शिखरं कस्यापि पर्वतस्य शिखरं स्वीकृत्य हरति नयति किं किम् इत्यर्थे एव किं स्वित् इति अन्यदन्वयम् अन्यत् अव्ययम्। आहो स्वित् इति यथा अस्ति तद्वदेव किं स्वित् किम् इत्येव अर्थः। सिद्धाङ्गनाः उन्मुख्यः सत्यः पश्यन्ति, उपरि मुखं कृत्वा पश्यन्ति। अतः उन्मुखीभिः सिद्धाङ्गनाभिः। ताश्च सिद्धाङ्गनाः कीदृश्यः इति चेत् अत्यन्तं मुग्धाः, अधिकं किमपि न जानन्ति। मुग्धाभिः सिद्धाङ्गनाभिः उन्मुखीभिः भवान् दृष्टः भवति। कथं दृष्टः भवति? चकितचकितम्, अत्यन्तं विस्मयेन भवान् दृष्टः भवति। कीदृशः भवान् इति चेत् दृष्टोत्साहः भवान्। यस्य सः भवतः गमने महान् उत्साहः अस्ति, भवतः उत्साहं ताः पश्यन्ति। अतः दृष्टोत्साहः भवान् मुग्धसिद्धाङ्गनाभिः उन्मुखीभिः दृष्टः भवति, आश्चर्येण दृष्टः भवति। किमिति? अद्रेः शृङ्गं पवनः हरति किम्। वायुः कस्यचित् पर्वतस्य शिखरम् उत्पाट्य नयन् अस्ति किम् इति ताः अत्यन्तम् औत्सुक्येन कुतूहलेन मुखम् उन्नमय्य भवन्तं पश्यन्ति। एतादृशः भवान् इदानीं प्रथमं स्थानात् अस्मात्, एतस्मात् स्थानात् प्रथमं खम् उत्पत, आकाशं प्रति उत्पतनं करोतु। एकवारं भूमितः आकाशं प्रति एकवारम् उत्पतनं करणीयं। टेक ऑफ इति वदन्ति किल। एकवारम् उत्पतनं करणीयम्। कथम् इति चेत् उदङ्मुखः सन् खम् उत्पत।
उदङ्मुखः सन् उत्तराभिमुखः सन् किमर्थमिति चेत् उत्तरे उत्तरदिशि एव हिमालयपर्वतः अस्ति अलकानगरं तत्रापि अस्ति अतः उदन्मुखः सन् खम् उत्पत आकाशमुद्दिश्य उत्पतनं करोतु कुतः इति चेत् अस्मात् स्थानात् कस्मात् स्थानात् इति चेत् यत्र सरसनिचुलात् अस्मात् स्थानात् अत्र अत्यन्तं सरसाः निचुलाः सन्ति सरसाः रसपूर्णाः निचुलाः नाम वानीरविशेषाः सामान्य अर्थं स्वीकुर्मः वयं सस्यविशेषाः सन्ति येषु रसः अधिकः अस्ति तादृशाः सरसाः निचुलाः यत्र सन्ति तादृशस्थानात् सरसनिचुलात् अस्मात् स्थानात् भवान् उदन्मुखः सन् खं नाम आकाशम् उद्दिश्य उत्पततु भवान् त्वं खम् उत्पत किन्तु एका जागरूकता ओढव्या का सा जागरूकता इति चेत् दिङ्नागानां पथि परिहरन् स्थूलहस्तावलेपान् मार्गे दिङ्नागाः ये सन्ति दिग्गजाः ये सन्ति अस्माकं पुराणानां चिन्तनानुसारेण अष्टानामपि दिशाम् अधिपाः दिग्गजाः भवन्ति ताः भारम् ऊढवन्तः भवन्ति दिग्गजाः भवन्ति दिशां गजाः दिग्गजाः भवन्ति दिङ्नागाः ते भारं तु वहन्तः भवन्ति शिरसा अनन्तरं किं कुर्वन्तः भवन्ति इति चेत् हस्तावलेपं कुर्वन्तः भवन्ति हस्तसञ्चालनम् इतस्ततः कुर्वन्तः भवन्ति दिग्गजाः सर्वदापि इतस्ततः हस्तसञ्चालनं कुर्वन्तः भवन्ति तन्मध्ये भवान् अनवधानात् तत्र गच्छति चेत् गजानां शुण्डायाः ताडनेन कदाचित् मृतः भवेत् अथवा पीडितः भवेत् अतः दिङ्नागानां स्थूलाः ये हस्तावलेपाः हस्तसञ्चाराः ये सन्ति तान् परिहरन् इत्युक्ते तेषां हस्तस्य सञ्चरणार्थं यः मार्गः अपेक्षितः तं मार्गं परिहृत्य तावत् स्थलं परिहृत्य भवान् अग्रे अग्रे गच्छतु तथैव आकाशमुद्दिश्य उत्पततु तर्हि अन्वयः पवनः अद्रेः शृङ्गं हरति किंस्वित् इति उन्मुखीभिः मुग्धसिद्धाङ्गनाभिः चकितचकितं दृष्टोत्साहः त्वम् अस्मात् सरसनिचुलात् स्थानात् उदन्मुखः सन् दिङ्नागानां खम् उत्पत पथि मार्गे दिङ्नागानां स्थूलहस्तावलेपान् परिहरन् खम् उत्पत अग्रे गच्छ इति तात्पर्यम् अन्तिमः श्लोकः अद्यतनः अग्रिमः 15 श्लोकः अस्ति रत्नच्छायाव्यतिकरैव प्रेक्ष्यमेतत् पुरस्तात् वल्मीकाग्रात् प्रभवति धनुष्खण्डमाखण्डलस्य येन श्यामं वपुरतितरां कान्तिमापत्स्यते ते बर्हेणेव स्फुरितरुचिना गोपवेशस्य विष्णोः रत्नच्छायाव्यतिकरः इव प्रेक्ष्यम् एतत् पुरस्तात् वल्मीकाग्रात् प्रभवति धनुष्खण्डम् आखण्डलस्य येन श्यामं वपुः अतितरां कान्तिम् आपत्स्यते ते बर्हेण इव स्फुरितरुचिना गोपवेशस्य विष्णोः
पुरतः एव कश्चन वल्मीकः अस्ति। वल्मीकः यत्र सर्पाः निवसन्ति वल्मीकः भवति। वल्मीकस्य अग्रभागात् आखण्डलस्य धनुष्कण्डं किञ्चित् प्रभवति। आखण्डलः देवेन्द्रः, इन्द्रः। आखण्डलस्य किञ्चित् धनुष्कण्डम् इन्द्रधनुः इति कथ्यते, रैन्बो इति वदन्ति। इन्द्रधनुः यदस्ति, आखण्डलस्य धनुष्कण्डं यदस्ति तद् वल्मीकस्य अग्रभागात् प्रभवति, उत्पन्नं भवति। इदमिदानीं तत्र वल्मीकस्य अग्रभागात् एकं सुन्दरम् इन्द्रधनुः अपि उत्पन्नम् अभवत् भवति। तद् कथम् अस्ति इति चेत् अत्यन्तं प्रेक्ष्यम्, प्रेक्षणीयम्, अत्यन्तं सुन्दरम् अस्ति। तत् कथमिव इति चेत् रत्नच्छाया व्यतिकरः इव। रत्नस्य कान्तिः, रत्नकान्तीनां मिश्रणं, विविधानां रत्नानां कान्तीनां मिश्रणम् अस्ति इव। इत्युक्ते विविधाः वर्णाः दृश्यन्ते। अतः रत्नच्छाया व्यतिकरः इव प्रेक्ष्यम् अस्ति, प्रेक्षणीयम् अस्ति। किम् एतत्? धनुष्कण्डं। कस्य? आखण्डलस्य धनुष्कण्डम् एतत् पुरस्तात् वल्मीकाग्रात् प्रभवति। पुरतः यः वल्मीकः अस्ति तस्य अग्रभागात् एतादृशं किञ्चित् इन्द्रधनुः इदानीं निर्मितं भवति, निर्मितम् अस्ति। पश्यतु। तदा भवान् कथं दृश्यते इति चेत् येन श्यामं वपुरतितरां कान्तिमापत्स्यते ते। भवतः शरीरं कीदृशम् इति चेत् अत्यन्तं श्यामं, कृष्णवर्णं। मेघस्य वर्णः कृष्ण अस्ति। तव श्यामं वपुः यदस्ति तत् अतितरां कान्तिम् आपत्स्यते। तत् महान् मेघः कृष्णवर्णः अस्ति। तन्मध्ये तस्य पृष्ठभागे वल्मीकाग्रे इन्द्रधनुः दृश्यते। तदा भवान् कथं दृश्यते इति चेत् बर्हेणेव स्फुरितरुचिना गोपवेशस्य विष्णोः। भगवान् श्रीमन्नारायणः यदा सः कृष्णावतारं कृतवान् आसीत् तदा गोपवेशं धृतवान् अस्ति। गोपवेशः अस्ति, सः पूर्णतः कृष्णः। सः स्फुरितरुचिं बर्हं धृतवान् अस्ति चेत् यस्मात् कान्तिः स्फुरति तादृशम् एकं बर्हं, बर्हः नाम मयूरपिञ्च। अतः बर्हेण, स्फुरितरुचिना बर्हेण गोपवेशधरः विष्णुः यत् सौन्दर्यं प्राप्नोति तादृशं सौन्दर्यं भवान् प्राप्नोति। अतः पुरतः वल्मीकाग्रात् आखण्डलस्य धनुष्खण्डं किञ्चित् प्रभवति, यच्च अत्यन्तं प्रेक्ष्यम् अस्ति। किमर्थं प्रेक्ष्यं भवति इति चेत् रत्नच्छाया व्यतिकरः भवति। तेन इन्द्रधनुषा भवान् गोपवेशस्य विष्णोः स्फुरितरुचिना बर्हेण वपुः यथा भवति, गोपवेशस्य विष्णोः वपुः यथा भवति तथा भवतः वपुः भवति। तादृश शरीरवान् भूत्वा भवान् अत्यन्तं प्रेक्षणीयः भूत्वा इतः निर्गच्छति इति वर्णनं करोति।